महाकारुणिक तथागत भगवान गौतम बुद्ध तथागतांचा सद्धम्म, तथागतांचा श्रावक संघ या तिन्ही रत्नांना सर्वप्रथम त्रिवार वंदन. विश्वरत्न परमपूज्य बोधिसत्व डॉक्टर बाबासाहेब आंबेडकर यांनाही त्रिवार अभिवादन. उपस्थित उपासक उपासिका बालबालिका सर्वांना भाद्रपद अमावस्येच्या शुभेच्छा. मंगलकामना मंगलमूर्ती. आज अमावस्या उपस्थिती या निमित्ताने आपण इथे सूत्र पठण करून घेणार आहोत, याला आपण परित्राण असं म्हणतो. तर हे परित्राण आपल्या सर्वांच्या हितासुखाकरिता तथागतांच्या करुणमयी हृदयातून निघालेलं हे करुणमय मैत्रीयुक्त चित्तातून सर्वांवर समान रूपाने वर्षा करणारा हे अमृत वर्ष आहे. या अमृत वर्षाच्या आपण सर्वांनी श्रद्धायुक्त चित्ताने एकाग्र चित्ताने याचा लाभ घ्यावा. परित्राण सुरू करण्या अगोदर परित्राणाकरिता याचना करावी लागते. तर सर्वांनी मिळून 3 याचना करायच्या, परित्राणाची याचना करायची. सर्वांनी 3 नमो तस्स भगवतो अरहतो सम्मा संबुद्ध असं म्हणायचं आहे एका स्वरात. म्हणते विपत्ती पटिवहाय सब संपत्ति सिद्धिया सब दुख विनाशाय सब भय विनाशाय सब रोग विनाशाय भवे दीर्घायुदायकं चित्तं उजुकरित्वानं परितं वृत्थ मंगलं द्वितीयंपि तृतीयंपि भन्ते विपत्ति पटिवहाय सब संपत्ति सिद्धिया सब दुख विनाशाय सब भय विनाशाय सब रोग विनाशाय भवे दीर्घायुदायकं चित्तं उजुकरित्वानं परितं वृत्थ मंगलं परितं वृत्थ मंगलं परितं वृत्थ मंगलं. तर आपण अशा प्रकारे याचना केलेली आहे की बनते सर्व आपत्ती विपत्तीपासून आमची रक्षा होण्याकरिता, सर्व प्रकारच्या दुखातून भयातून रोगातून मुक्त होण्याकरिता, सर्व प्रकारच्या संपत्तीचा लाभ होण्याकरिता, आम्हाला दीर्घायुष्य प्राप्त होण्याकरिता, निब्बाणाचा लाभ होण्याकरिता बनतेजी आमच्याकरिता परित्राण करा. अशा प्रकारे आपण याचना केलेली आहे. तर परित्राण श्रवण करत असताना ज्यांनी विपश्यना ध्यान साधना केली असेल त्यांनी ध्यान करत करत हे परित्राण श्रवण करायचे आहे. आणि ज्यांनी विपश्यना ध्यान साधना केली नसेल त्यांनी येणारा जाणारा जो शुद्ध स्वाभाविक जो श्वास आहे, ज्याला आपण आनापान म्हणतो, दोन्ही नाकपुड्यातून येत असतो, दोन्ही नाकपुड्यातून जात असतो, तर या येणाऱ्या जाणाऱ्या श्वासाचा स्पर्श जाणत आपण अशा प्रकारे श्रवण करायचे आहे. तर सर्वांनी तोंड डोळे बंद करायचे आहे, पाठ मान सरळ करायचे आहे. येणारा जाणारा श्वासावर लक्ष केंद्रित करत अथवा ध्यान करत करत आपण सर्वांनी या
परित्राणाचा लाभ घ्यायचा आहे. धम्मकायेन पश्यति. ठीक आहे, सर्वांनी एक 3 साधुवाद द्यायचा. संता तत्र गच्छन्तु देवता सद्धम्मा मुनिराजसे सुनन्तु सुखमुखदम् धम्मजनकालो वदन्ता धम्मश्रवणकालो वदन्ता परितं धम्मश्रवणकालो वदन्ता. नमोऽस्तु भगवतो अरहतो सम्मा सम्बुद्धस्स. नमोऽस्तु भगवतो अरहतो सम्मा सम्बुद्धस्स. नमोऽस्तु भगवतो अरहतो सम्मा सम्बुद्धस्स. ये संता संत चित्ताति शरणं शरणा एतलोकन्तरे वा भूम्मा भूम्मा च देवा गुणगण गहना व्यावटा सर्वकालं एते आयन्तु देवा वरकनकमय मेरुराजेव सन्तो सन्तो सन्तोष हेतु मुनिवर वचनं सोतुमगं समग्र. सर्वेषु च फलायेषु यथा देवाच ब्रह्मण यन्मेहि कथं तुय्यं सर्वसम्पत्तिसाधकं सभ्येतं न वेत्वा समग्रा शासने रता तमादरयिता हन्तो आरकासु विशेषतो शासना सच लोकाच्च उदिभवतु सर्वदा शासनं च लोकं च देवा रक्षन्तु सर्वदा सद्भवन्तु सुखी सत्ते परिवारे हि अत्तनु अनिगा सुमना हन्तु सर्वे यातिभिः राजतो वा चोरतो वा मनुष्यतो वा अज्ञितो वा उदकतो वा पिशाचतो वा आनुकतो वा कंटकतो वा नक्षतो वा जनपदरोगतो वा सदम्मतो वा असदिन्तितो वा सपुरीसतो वा चंदहत्ते अस्मीगोनुकुकुरहिवीचिका मनीषापिदीप्य अच्युतरच सुकरमयसयक्करक्कसाधुः नानाभयतो वा नानारोगतो वा नानाउपद्रतो सर्वे हरखङ्गहन्ते तेन सच्चवज्रेण सोपितेऽन्तु सभनाये तेन सत्यवचेन सर्वदुःखमया रोगा शोकान्तराय उपद्रवाय विनाशमिन्तु एतेन सत्यवचेन होतु मे जयमङ्गलम् ते. नमो भगवते
तस्य भगवतो अरहतो सम्मा सम्बुद्धः। तस्य भगवतो अरहतो सम्मा सम्बुद्धः। एवमे सुतम् एकं समयं भगवा सावतीं विहरति जैतवनेनाथ पिण्डिकस्यारामे अतको अन्तरा देवता अभिकन्ताय रतिया अभिकन्ताय वन्ना केवलकम्पं चैतवनं ओभासयित्वा तेन भगवा उपसङ्गमित्वा अभिवादयित्वा एकमन्तं अट्ठासि एकमन्तं खिताखोसा भगवन्तं गाताय जभासि। बहुदेवा मनुष्या च मंगलानि अचिन्त्य आकाङ्गमानसोतानं ब्रूहि मङ्गलमुत्तमम्। असेवनाच बालानं पंडितानं च सेवना पूजा च पूजनीयेतं एतं मङ्गलमुत्तमम्। कतिरूपदेशवासो च कुब्बे च कतपुण्यता अथ समापनिधि च एतं मङ्गलमुत्तमम्। भावसाच श्रीपञ्च विनयो च सुसुखिता सुभाषिता च या वाचा एतं मङ्गलमुत्तमम्। माता पितुपट्ठानं पुत्रदारस्य संगहो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमम्। दानं च धम्मचर्यं च नातिकानं च संगो अनुवज्यानि कम्मानि एतं मङ्गलमुत्तमम्। गारवो च निवातो च सन्तुति च गतनुता कालेन धम्मश्रवणं एतं मङ्गलमुत्तमम्। खन्ति च सोवच सत्ता समनान च दर्शनं कालेन धम्मसाकच्छा एतं मङ्गलमुत्तमम्। तपो च ब्रह्मचर्यं च आर्यसत्यान दर्शनं निब्बान सच्चिक्रिया च एतं मङ्गलमुत्तमम्। भुक्तस्य लोकधम्मे हि चित्तं यस्सं न कम्पति अशोकं विरजं खेमं एतं मङ्गलमुत्तमम्। एतादृशानि कृत्वा न सब्बतं सब्बत्तजोति गच्छन्ति तन्तेषां मङ्गलमुत्तमम् ते। एतेन सत्यवज्रेण सोतिते हन्तु सबरा एतेन सत्यवज्रेण सब दुःखा भया रोग शोकान्तरायुपद्रवाय विनाशमिन्तु। एतेन सत्यवज्रेण होतु मे जय मङ्गलम्। नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स। कोटि सत्सयुज चक्रवाळी सुदेवता येसानं पटिगयन्ति इंच वैशाली आपुरे रोगामनुसं दुविकं सम्भुतं त्रिविधं भयं हिप्पमन्तर्धापेसि परितं तं वनामहे। यानि च भूतानि समागतानि भूमानि वा यानि वा अन्तलिखे तथा यानि च भूतानि समागतानि भूमानि वा यानि वा अन्तलिखे सवेव भूता सुम्ना भवन्तु। अतोपि सक्कच्च शृणन्तु भासितं तस्माहि भूतानि समेत सभ्यमेतं करोतु मानुष्यापजाय दिवाचरतो च हरन्ति ये बलि तस्माहि निरक्षता प्रमत्ता। यं किञ्चिन्वित इदवाहुरं वा सज्ञेषु वा यं रत्नं परितं नन्नो समर्ति तथागतेन इदं विबुद्धे रत्नं परितं एतेन सत्येन सुवर्तिवन्तु। अयं विरागानतं पनितं यत् यज्ञशक्तिमुनिसमाहितो न तेन धम्मेन समति किञ्चिदपि धम्मे रत्नं परितं एतेन सत्येन सुवर्तिवन्तु। यं बुद्धश्रेष्ठो परिवर्णी सूचि समाधिमानन्तर्गिन्नमाहो समाधिना तेन समनुविद्यति इदंपि धम्मे रत्नं पनितं एतेन सत्येन सुवर्तिवन्तु। ये पूगलाट्ट सत्तपसत्ता चत्तारि एतानि युगानि हुन्तु ते दक्षिणीय सुगतस्य सावका एते सिद्धीनानि फलानि इदंपि संज्ञरत्नं पनितं एतेन सत्येन सुवर्तिवन्तु। ये सुपयुक्ता मनसादलेन निक्कामिनो गौतम शासनमि ते पतिपतामन्तं विज्ञ लद्धा मुद्दानि भुन्ति भुञ्जमाना इदंपि संज्ञरत्नं पनितं एतेन सत्येन सुवर्तिवन्तु। यतिन्दखिलो पट्विसितोऽसिया चतुर्विवातेय सम्पकम्पियत त्वं सपुरुषं वदामि योर्य सत्यानि अवेच पश्यति इदंपि संगे रत्नं पनितं एतेन सत्येन सुवर्तिवन्तु। ये अर्य सत्यानि विभावयन्ति गम्भीरपय्येन सुदेशितानि किञ्चापि ते हन्तु सपमत्ता न ते भवमट्वमादीयन्ति इदंपि संगे रत्नं पनितं एतेन सत्येन सुवर्तिवन्तु। सहलस्य दर्शन सम्पदाय तैषा धम्मा जेता भवन्ति सकाय दिट्टि विचिकितं चं शीलवतं वापि यदति किञ्चित्
चतुपायी विपुमुक्तो चाभिटाणानि अभुकान्तो इदं विसंगे रत्नं परितं एतेन सच्चेन सुवत्तिवन्तु किंचापि शोकं करोति पापं कायेन वाचा उदचेतसा वा सुतस्य पठिच्छदाय अभवत्तादित्यपद्दस्य उत्ता इदं विसंगे रत्नं परितं एतेन सच्चेन सुवत्तिवन्तु वनपगभ्येन तपसितज्ञे किं मानमासे पद्मस्मि किं मे तत्पमं धम्मवरं अदेशै निब्बाणगामी परमं हिताय इदं विबुद्धे रत्नं परितं एतेन सच्चेन सुवत्तिवन्तु वरवर्णवर्धवराहरोत्तरं धम्मवरं अदेशै इदं विबुद्धे रत्नं परितं एतेन सच्चेन सुवत्तिवन्तु खिन्नं पुराणं नौमत्ति संभवं विरतचिता इति के भवस्मि ते खिन्न बीजावो चन्दानि बन्ति धीरा यदय भवन्ति वो इदं विसंगे रत्नं परितं एतेन सच्चेन सुवत्तिवन्तु यानि भूतानि समागतानि भूमानि वायानि वन्तलिखे तथागतं देवमनुष्यपूजितं बुद्धं नमस्सामि सुवत्तिवन्तु यानि भूतानि समागतानि भूमानि वायानि वन्तलिखे तथागतं देवमनुष्यपूजितं धम्मं नमस्सामि सुवत्तिवन्तु एतेन सत्यवज्जेन सोतिते हन्तु सर्वदा एतेन सत्यवज्जेन सब दुःखा भया रोगा शोकान्तराय उपद्रवाय विनाशमेन्तु एतेन सत्यवज्जेन होतु मे जय मंगलं करणीयमत्कुशलेनं तं संतं पदं अभिसमेत सकोजोच सोजोच सोच समुद्वन्ति वाणी सन्तु सकोच सुबरोच अपकिच्चोच सल्लोकोति सन्तेन्द्रियोच निपकोच अपगब्बो कुलेषु निगिदो न च बोधं समाचारे किंचिन् विन्युपरे बोधे सुखिनः केमिनो हन्तु सभ्ये सत्ता भवन्तु सुखिता एकेचि पानभूतते तथा वा थावराव अणुशेषादि गावा ये मन्ताव मध्यमा रस्तानुकूला दिक्तावा एव अदिक्ता ये च दूरे वसन्ति विदूरे भूताव सम्भवे शिवा सभ्ये सत्ता भवन्तु सुखितता न परो परं निकवेत नाति मय्यत गतचिन् किञ्चि व्यारोधनापटिकसंयना इमय्यस्य दुःखमिच्छय माता यथा नियंकुतयायुषा एकपुत्रं रक्षेवं पिसभूतेषु मानसंभावय परिमाणं मेतं च सबलोकस्मि मानसंभावय परिमाणम् उदोदोचते च सम्मादं अवेरस्पतं पित्तं चरं निसिन्नवासयानवायावत् सुविदमिद्दु एतं सत्यदित्ये ब्रह्ममेतं विहारिद्मा दिट्टिचनुपगमशीलवादस्तनेन सम्पन्नो कामेजुने गीतं नैजातु गम्भसे पुनरेति एतेन सत्यवज्जेन सत्विते हन्ति सर्वदा एतेन सत्यवज्जेन सब दुःखभय रोग शोकान्तराय उपद्रवाय विनाशयन्तु एतेन सत्यवज्जेन होतु मे जय मंगलं निर्भक्ते मेतं इरापते मे छवपूते मेतं नागोतं के च अपादके मेतं दिपादके मे चतुपदे मेतं गोपदे मे माम पादको इंसु माम इंसि दिपादको माम चतुपदे इंसु माम इंसि गोपदो सभ्य सत्ता सभ्य पाना सभ्य भूता च केवला सभे भद्राणि पश्यन्तु मा किंचि पापमागम अपमान बुद्ध अपमान धम्म अपमान संग अपमान वंतानि शेषपानि ऐवेचिका सतपदी हुनुनागो सर्वमोषैका कथा में रक्ता कथा में परिता पटिकमन्तु सोम नमो भगवतो नमो सन्तनं ब्रह्मामुदानन्दे एतेन सत्यवज्जेन होतु मे जय मंगलं अवेरोमि अव्यभजोमि अनिगोमि सुखेतानं परिहरामि मातपितु आचार्य जाति समावेरावन्तु अव्यभजहन्तु अनिगावन्तु सुखेतानं परिहरन्तु आरक्क देवता भूमट्ट देवता रुक्कट्ट देवता आकाशट्ट देवता अवेरवन्तु भजवन्तु निगवन्तु सुखेतानं परिहरन्तु पूर्वमाय दिशाय पश्चिमाय दिशाय उत्तराय दिशाय दक्षिणाय दिशाय हेटिमाय दिशाय उपरिमाय दिशाय पूर्वमाय दिशाय पश्चिमाय दिशाय उत्तराय दिशाय दक्षिणाय दिशाय सबे सत्ता सबे पाणा सबे भूता सबे पुगला सबे अतभाव परियापन्ना सबे इत्यो सबे पुरुषा सबे अरिया सबे अनरिया सबे देवा सबे मनुष्या सबे अमनुष्या सबे विनिपातिका वेरा हन्तु अव्यवजा हन्तु अनिगा हन्तु सुखियतानं परिहरन्तु उदया भवगाच दया विचितो समन्त चक्रवालेषु ये सत्ता पटविचरा अव्यवजा विराच निदिक्काचानुपद्वा उदया भवगाच दया विचितो समन्त चक्रवालेषु ये सत्ता उदकेचरा अव्यवजा विराच निदिक्काचानुपद्वा उदया भवगाच दया विचितो समन्त चक्रवालेषु ये सत्ता आकाशेचरा अव्यवजा विराच निदिक्काचानुपद्वा एतेन सत्यवज्जेन सोचिते हन्तु सर्वदा एतेन सत्यवज्जेन सब दुःखा भया रोगा शोकान्तराय उपद्रवाय विनाशमेन्तु एतेन सत्यवज्जेन होतु मे जय मंगलं
अविद्या पच्चया संखार संखार पच्चया विज्ञान विज्ञान पच्चया नाम पच्चया सलायतन पच्चया पस्स पच्चया वेदना वेदना पच्चया तना पच्चया उपादान पच्चया भोगो पच्चया जाति जाति पच्चया जरा मरणं शोक परिदेव दुःख दो मनस्सुपाया समवन्ति एवमेतस्य केवलस्य दुःख कंदस्य समुदयोति अविद्या से विराग निरोध संखार निरोध विज्ञान निरोध नाम रूप निरोध सलायतन निरोध फस्त निरोध वेदना निरोध तना निरोध उपादान निरोध भव निरोध जाति निरोध जरा मरणं शोक परिदेव दुःख दो मनस्सोपायास निरोध होती एवमेतस्य केवलस्य दुःख खंडस्य निरोधो होति अनेक जाति संसारं खंडावि संगनि विसंगकारक संत दुःख जाति पुनः भकारक दिक्तोसि पुनगेन कासि सपाते पासुका भग्गा विसंगारतं चित्तं तन्हानं भयं जगाति एतेन सत्यवज्रेण भूतु मे जयमङ्गलं ते नमो सर्वतो संवदस नमो सर्वतो नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स आटनाटियं सुतं अपसन्ने नाथस्य शासने साधु सम्मते अमनुष्ये हि चण्डे हि सदा केविजकारिवि परिसानं चत्तसन्नं अहिंसाय च गुत्तिया यं देशे सीमावीरो परितंतं घनामये विपस्सी सच न मत्तु चक्कुमंत श्रीमतो सिकी सब सिच न मत्तु सब भूतानुकंपनो ये सब सच न मत्तु नाटक सतपसिनो नमत्तु ककुसंदस्स महारसेन प्रमद्दिनो कोणागमनस्य न मत्तु ब्राह्मणस्य उसिमतो कश्यपस्य न मत्तु विपमुक्तस्य सब्बदि अंगिरस्य न मत्तु सक्कपुत्रस्य श्रीमतो यो इमं धम्मं देशेसि सब दुःखापनुदरं ये चापि निभृता लोके यथा भूतं विपस्सिषु ते जनापि सुनातं महन्तं वितशारदा हितं देव मनुष्यानं यं नमं सन्ति गौतमं विद्याचरण संपन्नं महन्तं विदशारदं एते च सम्बुद्धा अनेक शतकोटियो सबे बुद्धा समसम्मा सबे बुद्धा दस बलुपेता सब्बे दस बलुपेता वेलाजे उपागरा सब्बे ते परिजानन्ति आसभठानमुत्तमं सेनानन्दते ते पैसासु विशारदा ब्रह्मचक्रं पवतेति लोके पटिवतियं उपेत्वा बुद्ध धम्मे ही 18 सही नायका 32 लक्षानुपेता चित्तानुव्यंजना धरा व्याम प्रभा सुप्रभा सबेते मुनिकुंजरा बुद्ध सब यूनो एते सब खिना सेवा जिन्ना महाप्रभा महातेजा महापय्या महाबला महाकारुणिका धीरा सभ्य सारं सुकारा दीपानाथ पतिठा च ताना लेना च पारिणं गतिबंधु महिषा सरहा च हितसिनो सदैव कसलोकस्य सबे एते परायण ते शीर्षापादे वंदामि पुरुषमुत्तमे वत्सा मनसा चैव वंदामि ते तथागते सैन्ये आसने ठाणे गमने चापि सर्वदा सदा सुखेन रक्षन्तु बुद्धा सन्ति करातु ते रक्षन्तु सन्तु मुक्तो सब भयै च सब रोगा विनिमुक्तो सब संताप वर्जितो सब वैरमन्ति कन्तु निभृतो च त्वं भवं तेन सच्चेन शीलेन खन्ति मेता बलेन च तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन चाति पुरुत्तमस्मि दिशा भागे सन्ति भूता महिन्दिका तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन च दक्षिणस्मि दिशा भागे सन्ति देवा महिन्दिका तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन च पश्चिमस्मि दिशा भागे सन्ति नागा महिन्दिका तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन च उत्तरस्मि दिशा भागे सन्ति यक्षा महिन्दिका तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन च पूर्वमेन रट्टरट्टो दक्षिणेन विवक्को पश्चिमेन विपक्को कुबेरो उत्तरं दिशं चक्तारो ते महाराजा लोकपालाय सुसिनो तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन च आकाशता च भूमट्टा देवनागा महिन्दिका तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन च इति मन्तो च ये देवा वसन्ताय शासने तेऽपि त्वं रक्षन्तु आरोग्येन सुखेन च सभ्ये ते यजन्तु सब रोग विनश्यतु माते भवन्तन्तराय सुखिति गायको भव अभिवादनशीलस्य नित्यमुडापचारिणो चत्तारो धम्मा वर्धन्ति
आयुर्नो सुखं बलंति तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स भोजंग सुत्त संसारे संसरंताण सब दुख विनाशके सद्धम्मे च भोजंगे मानसेन प्रमदिन भोजित्वा ये चीमे सप्ता तेभवा मुक्तकुत्तम अजातिमजरा व्याधि अमंतं निभयंगता एवमादि गुणपेतं अनेक गुण संगो औषधं च इमं मंतं भोजंगं च भणामहे भोजंगो सति संखातो धम्मानो विचयो तथा वीर्य पीति प्रसब्धि भोजंग च तथा परे समारूपेक्षा भोजंगा सत्यते सबदस्सिना मुनिना समदखाता भाविता बहुलीकिता सवंजिति अभियाय निब्बाणाय च बोधिया एतेन सत्यवज्जेन सोचिते हन्तु सर्वदा एकस्मिन् समये नातो मोगलानं च कස්සपो गीलाने दुखिते दिस्वा भोजंगे सतदेशै तेषं कनविनन्दित्वा रोगामुञ्चितं कणे एतेन सत्यवज्जेन सोचिते हन्तु सर्वदा एकदा धम्मराजापि गेलेनाभिपीडितो चुम्बधैर्येण त एवं वनापेतवानं सादरं समुदित्वान् आबाधा तम्माहुतासिठानसो एतेन सत्यवज्जेन सोचिते हन्तु सर्वदा परिणाते च आबाधा किमपि महिषिनं मग्गाहता किलेशाव पत्तानुपत्ति धम्मन्तं एतेन सत्यवज्जेन सोचिते हन्तु सर्वदा एतेन सत्यवज्जेन सब दुःखा भया रोगा शोका अंतराय उपद्रवाय विनाशमेन्तु एतेन सत्यवज्जेन होतु मे जय मंगलं ना कारुणिको नाको हिताय सपपाणिनं पूरयित्वा पारमितं संबोधिमुत्तमं एतेन सत्यवज्जेन होतु मे जय मंगलं जयंत बोधियामुले सत्यानंदिवडुनो एवं जय होतु जय सुजय मंगलं सक्कत्वा बुद्धरत्नंगो सदंगुत्तमं वरं हितं देवमनुस्सान बुद्ध तेजेन सत्यना न संतु पद्दवा सबे दुःखावसमन्तु ते सक्कत्वा धम्मरत्नंगो सदंगुत्तमं वरं परिरावसमनं धम्म तेजेन सत्यना न संतु पद्दवा सबे भयावसमन्तु ते सक्कत्वा संगरत्नंगो सदंगुत्तमं वरं आवणीयो पावणीयो संग तेजेन सत्यना न संतु पद्दवा सबे रोगावसमन्तु ते एं किंचिरत्नं लोके विद्यते विविधा पुतुरत्नं बुद्ध धम्म संग समानत्ति तस्मासोत्ति वन्तु नत्ति मे शरणं अय्यं बुद्धो मे धम्मो मे संगो मे शरणं वरंगे तेन सत्यवज्जेन होतु मे जय मंगलं सभ्यति ये जंतु सब रोग विनशतु माते भवन्तन्तराय सुखिदिगायिको भवतु सब मंगलं रक्षन्तु सब देवता सब बुद्धानुभावेन सदा सोत्ति भवन्तु मे भवतु सब मंगलं रक्षन्तु सब देवता सब धम्मानुभावेन सदा सोत्ति भवन्तु मे भवतु सब मंगलं रक्षन्तु सब देवता सब संगानुभावेन सदा सोत्ति भवन्तु मे नकते कहूतानं पापग निवारण परत्सानुभावेन हन्तु सबे पद्दवे यं निमित्तंगो मंगलं च यचामनापि सकमः सबे पापगो दुष्विनाकन्तं बुद्धानुभावेन विनाशमेन्तु यं निमित्तंगो मंगलं च यचामनापि सकमः सबे पापगो दुष्विनाकन्तं धम्मानुभावेन विनाशमेन्तु यं निमित्तंगो मंगलं च यचामनापि सकमः सबे पापगो दुष्विनाकन्तं संगानुभावेन विनाशमेन्तु एतेन सत्यवज्जेन सत्यते हन्तु सर्वदा एतेन सत्यवज्जेन सब दुःखभय रोग शोकान्तराय उपद्रवाय विनाशमेन्तु एतेन सत्यवज्जेन होतु मे जय मंगलं जय मंगल ठेवत सर्वांनी सोबत म्हणायचे आहे बाहु सहस्रमभिनि मितसायुधन्तं गिरिमेखलं उदितघोरं ससेनमारं दानादिधम्मविधिना जित्वा मुनिन्दो तन्ते जसा भवतु ते जय मंगलानि मारातिरेकमविजु जितसदरति घोरं तणालवकमकमकदयक खन्ति सुदन्तविधिना जितवा मुनिन्दो तन्ते जसा भवतु ते
जय मंगलानि नालागिरि गजवरं अतिमात्तभूतं भावद्विचक्रमसनीव सुदारुणन्तं मीतम्बुसेकविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जय मंगलानि उकीतखड्गमतिः प्रसुधारुणन्तं धावन्ति योजनपतङ्गुलिमालवम् ईदीभिसङ्कतमणौ जित्वा मुनिन्दो तन्तेजसा भवतु ते जय मंगलानि तत्त्वानकातमुदरम् इव गद्विनीया चिञ्चाय दुःखवचनं जनकाय मते संतेन सोमविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जय मंगलानि सत्यं विहाय मतिः चकवादकेतु वादाभिरोपितमनम् अत्यन्धभूतं पय्यापदीपजलितो जित्वा मुनिन्दो तन्तेजसा भवतु ते जय मंगलानि नन्दोपनन्दभुजगं विविधो महेन्द्री तेन तेरभुजगेन गमापयन्तु ईदुपदेशविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जय मंगलानि दुगाहदीप्तिभुजगे न सुदत्तहतं ब्रह्मा विशुद्धिज्योतिमिति बकाभिधानं यानाङ्गदेन विधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जय मंगलानि एतापि बुद्ध जय मंगलगाथा यो वाचको दिन दिने सरते मकन्दे हित्वाननेकविविधानि चुपदवाणी मोखं सुखं अधिगमीय नरोसपयो दानादिधम्म विधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जय मंगलानि साधु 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 बुद्धं नमामि धम्मं नमामि संघं नमामि। थोड़ी मंगलमय की करो।